यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरं। सर्वेषां शुभसायं नमांसि। अस्तु, अस्मिन् घट्टे स्मः। इदानीं मालविका सर्वैः अनुमोदनं प्राप्य इदानीम् अन्तः गतवती। तस्याः गमनानन्तरं महाराजस्य कीदृशी स्थितिः इति अत्र वर्णितम्। अत्रैव स्थगितम् एतत् पद्यम्। राजा स्वमनसः मनसि किं किं भवति इति अत्र वदति। तत्पूर्वं विदूषकः वदति, एतावान्मे विभवः भवन्तं सेवितुं। मम तु बहु प्रयत्नं कृतवान्, एतावत् पर्यन्तं मालविकाम् अत्रैव यथा तिष्ठति तथा कर्तुम् एतावान् मम सीमा अत्र एव स्थगिता भवति इति। तदा एषः वदति अलमलं परिच्छेदेन। Actually this word परिच्छेद, छेदा is cutting. Paritah chedaha. Paritah is from all the surfaces. When you are cutting something, you are giving it a shape. Atra alamalam parichedena is giving a perfect shape or all round this thing. It means giving it a finite this thing. Don't do that, he is asking. Don't give a limit. So, but I am telling about the word paricheda, how that has come. Later it has that meaning has the meaning has expanded, so it has become limit, like that. Finally, first it was giving a finite shape, then it has become, here in this context, its limit. Adyahi भाग्यास्तमयमिवाक्ष्णोः हृदयस्य महोत्सवावसानमिव द्वारपिधानमिव धृतेर्मन्ये तस्यास्तिरस्करिणीम्। भाग्यास्तमयमिव अक्ष्णोः हृदयस्य महोत्सवावसानमिव द्वारपिधानमिव धृतेः मन्ये तस्याः तिरस्करिणीम्। अन्वयं पश्यामः। तस्याः तिरस्करिणीम् अक्ष्णोः भाग्यास्तमयम् इव हृदयस्य महोत्सवावसानम् इव धृतेः द्वारपिधानम् इव मन्ये। पुनः वदामि, तस्याः, अत्र द्वितीयपादे अस्ति, तस्याः तिरस्करिणीम् अक्ष्णोः, अत्र प्रथमपादे अस्ति, अक्ष्णोः भाग्यास्तमयम् इव हृदयस्य महोत्सवावसानम् इव धृतेः द्वारपिधानम् इव मन्ये। किं किम् अनुभवति, किम् अनुभूयते महाराजेन इति पश्यामः। प्रथमम् आङ्ग्लभाषया एतस्य अर्थं वदामि, अनन्तरं सुलभम् एव अस्ति। एतेषां पद्यानाम् आङ्ग्लानुवादः न आवश्यकः, तथापि कदाचित् सम्यक् सुष्ठु अर्थः न ज्ञायते चेत् इति वदामि, तावदेव। I consider her disappearance. पुनः मन्ये, मन्ये इति क्रियापदं मन्ये। I consider तस्याः तिरस्करिणीम्,
her disappearance. Tiraskarini iti yavanika curtain also asti. Tiraskarini ityukte tirodhana sa idanim adrishya. Javanikayah prishthabhage sa adrishya jata. Ataha I consider her disappearance behind the curtain to be idanim upamanam mala arapsyate, like the termination of the good luck of my eyes. Akshnoho bhagyastamayam iva. Termination of the good luck of my eyes. Punaha, like the end of the great festivity of my heart. Hridayasya mahotsava avasanamiva. Avasana ityukte antyamiti. Hridayasya mahotsava avasanamiva. Like the closing of the door of happiness. Dhritehe dvara pidhanam iva. Dvara pidhanam. Pidhanam, apidhanam is shutting or closing. Iva manye. I consider. Evam chintayami iti vadati. संस्कृत भाषया वदामि. तस्याः इत्युक्ते कस्याः? मालविकायाः तिरस्करिणीं इत्युक्ते अदृश्यगतां तां तस्याः अदृश्यत्वं तिरोधानम् अक्ष्णोः भाग्यास्तमयम् इव. मम नेत्रयोः भाग्यस्य भाग्य अस्तमय इत्युक्ते सर्वम् अक्ष्णोः यत् कार्यं करणीयं तत् सर्वं समाप्य इदानीं नाशः आगतः तस्य. सूर्यस्य अस्तम् इति वदामः, अत्र भाग्यस्य अस्तमय, भाग्यनाशः इव. हृदयस्य मम मनसः महोत्सवस्य अवसानमिव. हृदये तां दृष्ट्वा उत्सवसदृशम् उत्साहः वर्धितः. प्रतिक्षणम् अहं सन्तोषम् अनुभवामि स्म. इदानीं यदा सा गतवती मम हृदयस्य महोत्सवस्यापि अन्त्यं जातम् इति मन्ये. अनन्तरं धृतेः. धृति इस् एक्चुअली fortitude or steadiness of mind. अत्र steadiness of mind कुत्र अस्ति? तस्याः वीक्षणे एव steadiness अस्ति. डिलैट् अथवा सुखं, तस्य प्रीति इति. धृतेः अत्र प्रीतेः. द्वारपिधानमिव. द्वारम् इत्युक्ते किं? प्रवेशमार्गः. द्वारपिधानं तदेव द्वारं यथा अहं पिधानं पिहितं कृतवान्, निरोधं कृतवान् एव मन्ये, संभावयामि. इत्युक्ते तस्य सर्वं शून्यमिव जातम् अग्निमित्रस्य. मन्ये, शङ्के एवम् एतत्र अत्र यद्यपि एकैकम् उपमालङ्कारस्य उदाहरणं, यदा एवं मन्ये इति भवति तत्र उत्प्रेक्षालङ्कारः, उपमाद्वारा उत्प्रेक्षालङ्कारः. अनन्तरं राजा अत्र मालविकायाः निर्गमनेन एव तस्य सन्तोषः अपि निर्गतः. तया सह एव मम सन्तोषः अपि गतः इति वदति. एकाकी, दुःखी एवं सर्वं हताशाम् अनुभवति. अस्तु, विदूषकः वदति अत्र साधु इति किम् उत्तमम् इति प्रशंसा एतद् न बोधकं न. साधु त्वं दरिद्रातुरैव वैद्येन उपनीयमान औषधिम् इच्छसि. तस्य किञ्चित् सः किम् एषः महाराजः एवम् आचरति? यद्यपि साधु ब्रेवो इति वदति सः, भवान् कथम् आचरति? त्वं दरिद्रातुरैव वैद्येन उपनीयमानम् औषधम् इच्छसि. भवान्, त्वम् इत्युक्ते हे मित्र, अग्निमित्र, कथम् आचरसि भवान्? दरिद्रातुर, आतुरः इत्युक्ते रोगपीडितः,
अत्र प्रेमरोगपीडितः दरिद्रः अपि अस्ति। रोगपीडितः यदा दरिद्रः अपि अस्ति सः वैद्यसमीपं गन्तुमपि तस्य समीपे गमनागमनार्थमपि धनं नास्ति। औषधार्थमपि धनं नास्ति। वैद्यः स्वयं रुग्णस्य समीपम् आगत्य औषधम् अपि यच्छति। तथा भवतः अस्ति इति वदति। त्वं दरिद्रातुर, अत्र क्षम्यतां, दारिद्रातुर इति अस्ति। अस्तु, अनन्तरम् एतत् समीकरोमि। दरिद्रातुर इव वैद्येन उपनीयमान औषधम् इच्छसि। विदूषकः अत्र किम् आत्मानं वैद्यं मनुते। त्वं स्वयं किमपि न करोति, मया एव सर्वं करणीयम्। अहमेव वैद्यः अपि भवामि, अहमेव भवतः प्रेमरोगस्य औषधमपि आनयामि, भवतः समीपमपि आगच्छामि, औषधमपि ददामि, तथा भवान् आचरति। इत्युक्ते मालविकाम् इदानीम् अग्निमित्रस्य रोगस्य औषधं किं? मालविकायाः आनयनं, तदपि मया एव करणीयम् इति सः वदति। He says, you are like a poor patient, your desire and you desire the medicine to be brought to you by the physician himself iti. तदा किं भवति? हरदत्तः प्रविशति। तस्य इदानीमपि न तस्य शिष्यायाः स्पर्धा इतोपि अस्ति, करणीयमस्ति। अतः सः आगच्छति, तस्य त्वरा अस्ति। प्रविशति। देवा मदीयम् इदानीम् अवलोकयितुं प्रयोगं क्रियतां प्रसादः। अत्र प्रसादः इत्युक्ते फेवर् इति, कृपया कृपां करोतु। मदीयं मम शिष्याद्वारा इदानीम् अवलोकयितुं द्रष्टुं, किं द्रष्टुं? प्रयोगं द्रष्टुं प्रसादः क्रियतां। कृपया मतिं करोतु, मम शिष्यापि इदानीं नाट्यप्रयोगं कर्तुम् इच्छति। राजा आत्मगतं स्वमनसि चिन्तयति। अवसितो दर्शनार्थः। अवसितः मया यत् दर्शनार्थः मम नेत्रयोः कार्यं समाप्तं, यत् द्रष्टव्यम् आसीत् तदानीमेव दृष्टं। किं पुनः किम् अस्ति द्रष्टुम् इति मनसि चिन्तयति। अवसितः इत्युक्ते अत्र दर्शनार्थः अवसितः इत्युक्ते द मोटिव ऑफ सीइंग is ended. Whatever I wanted to see and enjoy, that has already been done. तस्य कार्यं समाप्तं। प्रकाशम् उच्चैः वदति। दाक्षिण्यम् अवलम्ब्य सः यद्यपि इदानीं केवलं मालविकायाः नर्तनं द्रष्टुम् इच्छति स्म, स्पर्धाव्याजेन खलु, अतः इदानीं सः इच्छति वा न वा तत्र तथा कर्तुं न शक्यते। अतः दाक्षिण्यम् अवलम्ब्य, रिसार्टिंग टू पोलाइटनेस, सः एवं वदति। हरदत्ता पर्युत्सुका एव वयं। सत्यं, वयमपि भवतः शिष्यायाः नर्तनं द्रष्टुम् उत्सुकाः एव। हरदत्तः अनुगृहीतोऽस्मि इति वदति। अनुगृहीतोऽस्मि, अहम् अतीव सन्तुष्टः अस्मि। तदा एव नेपथ्ये प्रायः तदा मध्याह्नः समयः, यतः दीर्घकालपर्यन्तं मालविका नर्तनं कृतवती। प्रातः आरब्धः स्पर्धा, एषा एव प्रथमम् आगतवती, नर्तनं कृतवती। पुनः विदूषक, परिव्राजिका, महाराजदारिण्याः एतेषां मध्ये पुनः किञ्चित् नर्तनविषये निर्णयं श्रावयितुं समयः जातः, मध्याह्नः इदानीम्। अतः वैतालिकः आगच्छति। वैतालिकः इत्युक्ते he is a sort of bard or like people whose duty is to announce fixed periods of the day by singing a verse, or it can be verses also, in praise of the king. वैतालिकः इदानीं वेङ्कटेश्वर सुप्रभाते अपि कुत्रचित् एतदागच्छति। देवं वेङ्कटेश्वरं तत्र वैतालिकाः आगत्य सुप्रभातगीतं गायन्ति, मध्याह्ने गायन्ति, एवमेव सन्ध्यासमये सर्वदा रात्रौ अपि तथैव। वैतालिकः
विविधेन तालेन चरति. Maybe that is one way of why that word has come. वैतालिकः. ते प्रायः विविध तालबद्धगीतानि गायन्ति. सः वदति, जयतु देवः उपारूढो मध्याह्नः सविता. मध्याह्नः सविता, मध्यमह्नः सविता उपारूढः. इदानीं सविता सूर्यदेवः मध्याह्नः जातः, तत्र उपरि मध्य काले आकाशे मध्ये आगतः. तथा हि सूर्यस्य वर्णनं करोति सः. पत्रच्छायासु हंसा मुकुलितनयना दीर्घिका पद्मिनीनां सौधान्यत्यर्थतापाद्वलभिपरिचयद्वेषि पारावतानि बिन्दूत्क्षेपात् पिपासुः परिपतति शिखी भ्रान्तिमद्वारियन्त्रं सर्वैरुस्रैः समग्रैस्त्वमिव नृपगुणैर्दीप्यते सप्तसप्तिः. इदानीं वैद्याः इदानीन्तनकाले सर्वे प्राणायाम कुर्वन्तु, श्वासोच्छ्वास दीर्घ एवं कुर्वन्तु इति. मम एषः एव अहं वदामि, एतत् पद्यं 10 वारं पठन्तु सर्वे. सर्वेषां श्वासोच्छ्वासं सम्यक् भवति. स्रग्धरा छन्दः 21 अक्षराणि सन्ति. एकैकपादेपि एवमेवं सप्तानां मध्ये यतिः. You can take a pause after 7 letters in this 777, like that it is arranged. But एकैकं पादं एकेन श्वासेन पठन्तु. 10 वारं पठन्तु, तदा अतीव श्वासकोशस्य महती शक्तिः आगच्छति. पत्रच्छायासु हंसा मुकुलितनयना दीर्घिका पद्मिनीनां सौधान्यत्यर्थतापाद्वलभिपरिचयद्वेषि पारावतानि बिन्दूत्क्षेपात् पिपासुः परिपतति शिखी भ्रान्तिमद्वारियन्त्रं सर्वैरुस्रैः समग्रैस्त्वमिव नृपगुणैर्दीप्यते सप्तसप्तिः. तत्र नाभिः अस्ति खलु, तत्र हस्तं न्यस्य एतत् पद्यं पठन्तु, प्रयोगं कुर्वन्तु अद्य सर्वे. एवं हस्तं कीप योर लेफ्ट हैंड ऑन योर नेवल and read this shloka with very conscious about alpa prana, maha prana and all that. Definitely you will see the change. अस्तु, एतत् अन्वयं वदामि. अत्यर्थतापात्, अत्र द्वितीयपादे अस्ति खलु, सौधान्यत्यर्थतापात् एवम् अस्ति. प्रथमं पदच्छेदं करोमि. पत्रच्छायासु हंसाः मुकुलितनयनाः दीर्घिका पद्मिनीनां सौधानि, तत्र सौधं सौधे सौधानि, सौधानि अत्यर्थतापात्, तत्र चष्त्वसन्धिः, तापात् वलभिपरिचयद्वेषि पारावतानि, तत्र समासः, अतः मध्ये पदच्छेदं कर्तुं न शक्यते. वलभिपरिचयद्वेषि पारावतानि बिन्दूत्क्षेपात् पिपासुः परिपतति शिखी भ्रान्तिमत् वारियन्त्रं सर्वैः उस्रैः समग्रैः त्वम् इव नृपगुणैः दीप्यते सप्तसप्तिः. प्रथम पदम् अत्यर्थतापात्. अत्यर्थतापात्, अत्यर्थतापात् इत्युक्ते अतीव तापात्, घर्मः अधिकः अस्ति. हिंदी भाषायामपि गर्मी इति वदामः. तत्र महाप्राणः प्रायः न स्यात्. गरम गर्मी, अत्र घर्मः इति अस्ति. बहु तीक्ष्णता यदा भवति सूर्यस्य, घर्मः इति, आतपः, एतत् सर्वं समानार्थकपदानि. अत्यर्थतापात् के किं कथम् आचरन्ति इति. हंसाः
दीर्घिका पद्मिनीनां पत्रच्छायासु मुकुलितनयनाः। इदानीं बहु सुलभं भवति यदा एवं अर्थानुगुणं पदानां योजनं भवति, संयोजनं भवति। अत्यर्थतापात् अतीवतापात् हंसाः किं कृतवन्तः? दीर्घिका पद्मिनीनां पत्रच्छायासु मुकुलितनयनाः नयनाः अभवन् जाताः एवं क्रियापदं योजयितुं शक्यते। अनन्तरं द्वितीयपादे सौधानि, तत्र सौधानि अनन्तरम् एकमेव पदं वलभिपरिचयद्वेषि पारावतानि, तत् सम्पूर्णम् एकमेव पदं। तृतीयपादे बिन्दूत्क्षेपात् पिपासुः शिखी भ्रान्तिमत् वारियन्त्रं परिपतति। बिन्दूत्क्षेपात् पिपासुः शिखी, शिखी इत्युक्ते शिखा अस्य अस्ति इति, शिखी इति मयूरः। शिखी भ्रान्तिमत् वारियन्त्रं परिपतति। अनन्तरं सर्वैः उस्रैः सप्तसप्तिः समग्रैः नृपगुणैः त्वम् इव दीप्यते। सर्वैः उस्रैः सप्तसप्तिः समग्रैः नृपगुणैः त्वम् इव दीप्यते। इदानीं पश्यामः। पुनः यदि आवश्यकम् आङ्ग्लभाषाया एकवारं पठामि, अनन्तरं एकैकस्य पदस्य अर्थं वदामि। द गीस्, हंसाः, हंसस्य गीस् इति हंसपक्षिणः प्रायः काल्पनिकः इति संस्कृतसाहित्ये तु बहुधा एतेषाम् उल्लेखः भवति। यदा नीरक्षीरयोः मिश्रणं दीयते, हंसाः केवलं क्षीरस्य अंशं स्वीकुर्वन्ति। नीरक्षीरन्याय इत्येव अस्ति। हंसपक्षिणः तत्र त्रयः प्रकाराः, राजहंस, कलहंस, अन्यदेकमस्ति, त्रयः भेदाः सन्ति। हंस प्रायः स्यात्, मानस सरोवरं मानसमेव इच्छन्ति ते, एवं बहवः पक्षिणः इदानीं न सन्ति। अतः हंसाः संस्कृतकाव्येषु अतीव प्रसिद्धाः। यदा वयं वदामः मम पाठनेपि नीरक्षीरन्यायेन केवलं क्षीरं स्वीकुर्वन्तु, यद् आवश्यकं यत् सत्त्वयुतं तत् स्वीकुर्वन्तु, यदि जलम् अस्ति तद् दोषाः सन्ति तद् त्यजन्तु इति, तत् बहु सामान्यतया नीरक्षीरन्याय इति वदामः। अत्र the geese have their eyes half closed under the shade of the leaves of the lotus plants in the pleasure tank. Dirghika Padmini, pleasure tank. Mukulita Nayana, Mukulita is like a bud, Mukula is a bud. The eyes are half closed, they are neither asleep nor awake. So they have the eyes half closed under the shade of the leaves of the lotus plants in the pleasure tank. The mansions, Saudhani, the mansions on account of the extreme heat have become such as having their sloping roofs shunned by the pigeons. Valabhi parichaya dveshi paravatani. Astu ekaikam padam vadami anantaram. And then Shikhi, the peacocks, desirous of drinking the drops of water thrown up, flies round the revolving water wheel. Variyantram flies round the revolving or move around like hover water wheel. And Saptasaptihi, the sun blazes with all his rays falling perpendicularly on in their fullness, as though as if are they like your princely qualities. The last pada,
it's talking about the king. Just as the sun is blazing with all radiance, bhavanapi samagraihi gunaihi deepyate. So it's a sort of praise comparing the king with the sun. Ekaikam padam pashyamah idanim. हंसाः अत्यर्थतापात् इदानीम् अतीव तापः अस्ति, मध्याह्नकालः अस्ति, अतः प्रायः प्रातःकाले पक्षिणः सर्वे बहु क्रियाशीलाः भवन्ति। मध्याह्नकाले गृहपरिसरे अपि तथा वयं न पश्यामः। प्रातः सर्वे कार्योन्मुखाः भवन्ति, अतः इदानीं मध्याह्नकाल सूर्यः बहु तीक्ष्णतया, तपनः इत्येव तस्य नाम, तस्य तापः अधिकः अस्ति, अतः अत्यर्थतापात् अतीव उष्णता कारणेन हंसाः हंसपक्षिणः दीर्घिका पद्मिनीनां पत्रछायासु, दीर्घिका इत्युक्ते दीर्घिका वापि, द टैंक्स, द पाण्ड्स्, पद्मिनी कमलं, तत्र दीर्घिका पद्मिनीनां पत्रछायासु, the lotus leaves are very broad, so these hamsas, they are trying to go behind the leaves, that are below the leaves. katham tesham netram katham asti, mukulita nayanaha, the eyes are half closed, tatha asti. कालिदासः प्रकृतिप्रियः, तस्य यं कमपि काव्यं वा नाटकं वा यत्किमपि स्वीकरोतु, he goes along with the nature and human nature, they go side by side, and how human nature is influenced by nature, तदपि सः एकः अतीव प्रसिद्धः मनोविज्ञानी सः। अतः इदानीं एतत् मेघदूते वा अभिज्ञानशाकुन्तला तत्र वा रघुवंश वा यत्र कुत्रापि कालिदासः प्रकृतिवर्णनं विना कालिदासस्य काव्यमेव नास्ति। केवलं तथा न, यदा तत्र बाह्यसौन्दर्येण सह परिसरसौन्दर्येण सह मनः अपि उल्लसितं भवति। एवं बहु कारणानि अपि सन्ति। अत्र ते दुःखिताः इति न, तेषां कार्यमपि समाप्तम्। इदानीं मुकुलितनयनाः पत्रस्य छायायां ते विश्रामं कुर्वन्ति। अनन्तरं सौधानि, सौधानि राजसदनानि। सौध, तत्र सौध इति पदस्य व्युत्पत्तिः सुधा, सुधा इस् the white wash, that what is that, yeah, white wash. Maybe usually those were the only ones which were shining very bright with that white paint. So atah eva tesham namani saudham iti manni. Saudhani katham santi rajasadanani valabhi parichayadveshi paravatani. Valabhi, that is the sloping roof, usually that is stretched beyond the outer wall, that horizontal this thing where the beam, where pigeons they get usually if you see the roof, tiled roof houses, that horizontal bar will be there, that wooden horizontal pole like thing. So usually they perch on that wooden beam. So that is Valabhi. So even in Rajaprasadaha tad bhavati Valabhi Gopanasa iti tasya anya Amarakoshe tatha asti. Gopanasi, Gopanasi is the other name for that place. See, Valabhi Parichaya, usually Parichayas, they are very familiar with that. That means every day they have the habit of coming and sitting there. Kintu idanim kim kurvanti वलभि परिचय द्वेषिणः इदानीं तद् न इच्छन्ति, यतः तत्र तापः अत्यधिकः अस्ति, अतः that has been शून्यम् इदानीं. सौधानि वलभि परिचय द्वेषि पारावतानि, they have been devoid of all these pigeons usually who sit there. That means it is noon, so they have gone somewhere because of the heat. Anantaram Bindut Kshepat Pipasuhu, they are Shikhi,
the peacock, Pipasuhu, is very thirsty. Bindut Kshepat, usually Variyantra is that turning wheel, or it can be even the fountain. Yatra jalam jala bindu bindavaha utshiptaha bhavanti. Ataha tad utshipta jala bindun patum te icchanti. Ataha brahmanaha variyantram paritaha. That wheel is turning. Bhrantimat variyantram te paripatati. Bindu tad jalasya pekshaya. They are also moving around that variyantra. And then sarvaihi usraihi. Usram ityukte kiranam iti. Kiranosra mayukhamshu. Amarakoshe kiranam usram mayukhaha amshu. Amshuman iti suryasya nama asti. Usraha ityukte pi kiranaha. सर्वैः उसरैः सर्वैः किरणैः इदानीं मध्यकालसूर्यं पश्यामः चेत् सर्वत्र तस्य तेजोमय किरणानि भवन्ति सर्वैः किरणैः सप्तसप्तिः अत्र सप्तसप्तिः इति तत्र अर्थद्वयम् अस्ति एकं तु सप्ति इति पदस्य अश्वः इत्यपि अस्ति अनन्तरम् अन्यत् तु Sapta means spreading. Sapti means race. With the race spreading. It's an adjective for Surya. Sapta saptihi Suryaha atava saptashvaha samagra sarvaihi usraihi sarvaihi kiranaihi samagraihi nripagunaihi tvamiva Suryasya तथा महाराजस्य तुलना कृता अस्ति सामान्य धर्मः यथा सूर्यः पोषयति सर्वान् जन्तून् पोषयति तत्र पोषन् इत्येव नाम तस्य अतः यथा सूर्यः सर्वत्र सूर्योदयेन सह समग्रं जगत् जागरितः भवति कार्यप्रवृत्तः भवति सूर्य आराधनं कुर्वन्ति एवं सूर्योपासनां कुर्वन्ति बहु कार्याणि भवन्ति खलु तथा यथा सूर्यः किरणैः आगतः भवान् कथमस्ति समग्रैः नृपगुणैः नृपः नराणाम् अधिपः भवान् नराधिपः भवान् अपि सप्तसप्तिः इव दीप्यते यथा सूर्यः इदानीं अतीव तीक्ष्णः तेजोमयः अस्ति भवान् अपि तथैव इति एकं तु तस्य कार्यं समयस्य बोधनं तथैव महाराजस्य प्रशंसा अपि भवति विदूषकः एतदेव इच्छति स्म अपिहा ओ एवं सः करोति अपिहा इत्युक्ते ओहो किं मम अत्यन्त सांप्रदायिक ब्राह्मणस्य भोजनवेला जाता इति तथा अपिहा स्नानभोजनवेला संवृत्तात्र भवतः सन्ध्यावन्दनं करणीयम् अनन्तरं तत् सन्ध्यावन्दनं केवलं भोजनार्थं पूर्व एतत् कार्यम् अतः स्नानभोजनवेला संवृत्ता अत्र भवतः केवलं स्वविषये अत्र भवतः इत्युक्ते महाराजस्य स्नानभोजनवेला सन्ध्यावन्दनादिकं मध्याह्नविधयः भवन्ति तस्य वेला समयः संवृत्तः जातः अनन्तरम् अतीव एतत् वदति उचितवेलातिक्रमे चिकित्सका दोषम् उदाहरन्ति चिकित्सकाः वैद्याः उचितवेला अतिक्रमे if you don't consume or eat properly timely meals in regular that time दोषम् उदाहरन्ति एतत् आरोग्यार्थम् अतीव कष्टम् उत्पादयति ते दोषम् इत्युक्ते तथा न करणीयम् आरोग्यदृष्ट्या तद् उत्तमं न इति वैद्याः वदन्ति इति राजा तस्य किं विदूषकस्य मया यत् करणीयम् आसीत् तत् कृतवान् अस्ति इदानीं तु महाराजः अपि न इच्छति हरदत्तस्य शिष्यायाः कथमपि किन्तु सः दाक्षिण्यवान् अतः मया एव किमपि कृत्वा द्वितीयस्पर्धायाः कथमपि विघ्नः आचरणीयः अद्य इति महाराजः हरदत्तं पृच्छति हरदत्त
किं भणसि भवान् किं वदति किं वदसि त्वं किं वा वदेत् सः हरदत्तः एवं एषः वदति चेत् हरदत्तः वदति नास्ति अवकाशो मद्वचनस्य मद्वचनस्य मम वचनस्य what can I say नास्ति अवकाशः there is no room for my words इत्युक्ते I can't say anything राजा हरदत्तं विलोक्य तं दृष्ट्वा तेन हि तर्हि त्वदीयम् उपदेशं श्वः वयं द्रक्ष्यामः चिन्ता मास्तु निराशः न भवतु त्वदीयम् उपदेशं भवतः शिक्षां श्वः वयं द्रक्ष्यामः विश्राम्यतु भवान् अपि गच्छतु मध्याह्नविधिम् आचरतु इति हरदत्तः यदाज्ञापयति देवः इति निष्क्रान्तः निर्गच्छति देवी इदानीं धारिणी अग्निमित्रम् उद्दिश्य वदति निर्वर्तयतु आर्यपुत्रो मध्याह्नविधिं कदाचित् पाठान्तरे मज्जनविधिम् इत्यपि अस्ति मज्जनम् इत्युक्ते स्नानादिकं मध्याह्नविधिं तदपि भवति निर्वर्तयस्व तत् सर्वं करोतु एतद् आचरतु आर्यपुत्रः इत्युक्ते सा राजानं सम्बोधयति महाराजा भवान् अपि मध्याह्नविधिं तत्सर्वं करोतु विदूषकः भवति विशेषेण पानभोजनं त्वर्यताम् विशेषेण पानभोजनं विधविधपानानि भोजनानि सर्वं भवति त्वर्यतां तत्र त्वरा शीघ्रं गच्छामः इति परिव्राजिका अपि स्वस्ति भवते उत्थाय सर्वेषां स्वस्ति वाचनम् उक्त्वा गच्छति सपरिजनया देव्या सह निष्क्रान्ता सापि गतवती इदानीं विदूषकः राजा एते द्वयोः एवं भवति भो न केवलं रूपे शिल्पेऽप्यद्वितीया मालविका सः पुनः मालविकायाः किमपि मध्ये वक्तुम् अवकाशः एव न प्राप्तः नर्तनस्य समापनानन्तरं सर्वे तत्रैव आसन् अतः तद्विषये किमपि एतत् वार्तालापः परस्पर विचारविनिमयः करणीयं खलु अतः सः वदति भो न केवलं रूपे मालविकायाः रूपं केवलं बाह्यरूपेण सा सुन्दरी न शिल्पेऽपि अद्वितीया शिल्पमित्युक्ते नाट्ये शिल्पकलायां नाट्यकलायामपि अद्वितीया she has unparalleled beauty इत्युक्ते ब्यूटी ब्रेन् उभावपि तस्याः अस्ति इति राजा वदति अव्याजसुन्दरीं तां विज्ञानेन ललितेन योजयता परिकल्पितो विधात्रा बाणः कामस्य विषदिग्धः अव्याजसुन्दरीं तां विज्ञानेन ललितेन योजयता परिकल्पितो विधात्रा बाणः कामस्य विषदिग्धः सः वदति कथं एषः सृष्टिकर्ता एतस्याः सृष्टि कृत्वा एवं बहु कष्टं दत्तवान् मह्यम् इति अन्वयं वदामि अव्याजसुन्दरीं तां ललितेन विज्ञानेन योजयता अव्याजसुन्दरीं तां ललितेन विज्ञानेन योजयता विधात्रा कामस्य विषदिग्धः बाणः परिकल्पितः परिकल्पितो इत्युक्ते तत्र विसर्ग संधिः विधात्रा कामस्य विषदिग्धः बाणः परिकल्पितः the creator vidhata vidhatra ityukte tritiya vibhakti the creator by endowing her who is very naturally avyaja sundari very artlessly without any external ornaments very naturally beautiful so by creating her or by endowing her the beauty with attractive accompaniments अन्य ललितेन विज्ञानेन what are the accompaniments नाट्यशास्त्रे नाट्यशास्त्रे इत्युक्ते तत्र गायनमपि भवति
नर्तने, नृत्ये, अभिनये, गायने सर्वत्र सा अतीव निपुणा अस्ति। एवं कृत्वा he has prepared an arrow for the god of love steeped in poison. Kamasya vishadigdaha banaha. That means I have been wounded by the poisonous arrow of Malavika's beauty. तत्र अव्याजेन अर्थं पश्यामः। अव्याजसुन्दरीं तां ताम् अव्याजसुन्दरीम् अव्याज भूषणादि उपचाराभावेन किमपि भूषणं नास्ति तथापि सा सहजसुन्दरी अस्ति। तां सृष्टिकर्ता किं कृतवान् अस्ति? सा तु सुन्दरी अस्ति। तेन सह ललितेन विज्ञानेन योजयता। सः किं कृतवान् अस्ति? ललितेन अत्यन्त सुभगेन अथवा सुन्दरेण विज्ञानेन संगीतकला इत्यादि परिज्ञानेन ज्ञानेन योजयता योजयता सा युक्ता अस्ति। ललितकला युक्ता वल्लभा एवं पदं भवति। ललितेन विज्ञानेन योजयता ललितकलाभिः युक्ता भूत्वा कथमस्ति? कामस्य मन्मथस्य विषदिग्धः बाणः। यथा कामस्य बाणः कः? पुष्पमेव। पुष्पबाणः इति तस्य अपरं नाम। पुष्पमेव बाणः सः। कथमस्ति सः बाणः? विषदिग्धः इत्युक्ते द्रष्टुम् अतीव सुन्दरं, किन्तु तस्य परिणामः अतीव भयङ्करः। भयङ्करः इत्युक्ते अत्र वेदनाम् उत्पादयति। प्रेमरोगिणां कामबाणः यदा मन्मथः प्रेमरोगेण कोऽपि पीडितः भवति, यत् सुन्दरं पश्यति, चन्द्रं पश्यति चेत् सः दुःखितः भवति। एवं तस्याः सौन्दर्येण मम पीडा एव अधिका जाता। यतः इतोपि द्रष्टुम् इच्छा भवति, किं वा करोमि इति मनसि एवं निराशा भवति। एवं अतः बीन् वेरी सिवियर्ली वुण्डेड्। विषदिग्धः बाणः परिकल्पितः। दट् हेस् बीन् बाणवत् मालविकायाः रूपं, लावण्यं तथा नाट्य कौशलं सर्वं दृष्ट्वा एवं चिन्तयामि, तथा जातः। किं बहुना चिन्तयितव्योऽस्मि। विदूषकमुद्दिश्य वदति चिन्तयितव्यः अस्मि इत्युक्ते स्वविषये वदति। भवता अहं चिन्तयितव्यः अस्मि। That means you must think about me. You must always think about me, or you must think seriously about me. मम विषये भवान् इतोपि चिन्तनम् इत्युक्ते उपायः करणीयः। भवतापि अहं। विदूषकः वदति अस्तु डील एतत्। भवान् किमपि इच्छति चेत् ममापि भवान् मम विषये अपि भवता चिन्तनीयं खलु। भवतापि अहं। कस्मिन् विषये? भोजनविषये तावदेव। सः अन्यं किमपि न इच्छति, केवलं स्वादिष्टं भूरि भोजनम् इच्छति। तद् यदा उदरं पूर्णं भवति तदा एतदपि मस्तिष्कं मस्तकेपि कार्योपायाः सर्वं एकस्य अनन्तरम् एकं स्फुरन्ति। अतः सः वदति भवतापि अहं। तावदेव, अधिकं न वदति। भवतापि अहम्। संस्कृतसम्भाषणं ये कर्तुम् इच्छन्ति एतत् एवमेव स्वीकर्तुं शक्नुमः। We need not complete the sentence every time with a verb or anything. Initially usually we follow that rule. किं बहुना, what else, एतत् सर्वम्। अनन्तरं भवतापि अहम्। Even you have to think about me. Nothing. भवतापि अहम्, तावदेव। दृढं विपणिकन्दुरिव मे उदराभ्यन्तरं दह्यते। म इति अस्ति, मे इति अर्थः तत्र। दृढं विपणिकन्दुरिव। विपणि इस् द मार्केट प्लेस। कन्दु इस् लोहमय पाकपात्रं। तत्र स्वेदनी इति अस्ति। इट्स् लैक् अन् oven or we say tawa. Even that it can be that a metal container where it is cooked. Vipani kanduriva ityukte
like atra my stomach is like a burning oven, like hot oven, hot tava. Udarabhyantaram dahyate antaha bubukshaya aham bahu kashtam, like a frying pan or oven, bahu kashtam anubhavami. Dahyate ityukte bubuksha badhate. पुनः राजा वदति एवमेव भवान् सुहृदस्ते त्वरताम् यथा इदानीं भोजनविषये त्वरा अस्ति उत्सुकता अस्ति किं खादामि इति तत्र इच्छा अस्ति एतदेव स्वादु खादनीयम् इति सुहृदर्थे मम विषये स्नेहितोऽहं मम विषयेपि त्वरतां स एव भावः भवतु गृहीतक्षणोऽस्मि गृहीतक्षणः इत्युक्ते अहं यत् करणीयं तत् सर्वं कुर्वन्नेव अस्मि क्षण इति तत्र इत्युक्ते डिटर्मिनेशन् गृहीतक्षणः अस्मि अहं तु सिद्धः अस्मि इति किन्तु मेघोपरुद्धज्योत्स्नेव पराधीनदर्शना तत्र भवति इत्युक्ते मालविका किन्तु अहं तु सर्वं कर्तुं सिद्धः अस्मि किन्तु तत्र कारणं विघ्नं किं कथमस्ति मेघोपरुद्ध ज्योत्स्ना इव मेघोपरुद्ध मेघमाला इव अस्ति का क्षम्यतां तत्र भवति इत्युक्ते धारिणी देवी तत्र भवति देवी धारिणी मेघमाला यथा अस्ति ज्योत्स्ना पराधीन दर्शन ज्योत्स्ना इव एवमस्ति धारिण्याः उपमा अत्र मेघमाला क्लौड्स् तत्र द क्लौड्स् हैव कवर्ड द मूनलाइट हू इज द मून हियर मालविका सा चंद्रमुखी अस्ति मालविकायाः चंद्रिक ज्योत्स्नां द ब्राइट लाइट ऑफ हर फेस चंद्रमुख्याः चंद्रिकां मेघोपरुद्ध तत्र भवति सो धारिणी इज she is warding up or she is like an obstacle to see the moon face of the moon like face of Malavika paradhina darshana तत्र पराधीन दर्शन तद् द्रष्टुं बहु कष्टं यतः सा इदानीं धारिणी देव्याः दास्यत्वे तत्र अन्तःपुरे तस्याः अधीने अस्ति अतः मेघोपरुद्ध ज्योत्स्ना इव अस्ति ज्योत्स्ना इव धारिणी अस्ति तत् धारिण्याः विशेषणं तत्र भवान् अपि एंड भवान् कथम् अस्ति शूनोपरिचरो विहङ्गम इव अमीषा इत्यपि अस्ति अभिलाषा इत्यपि अस्ति पाठान्तरे अभीशलोलुपो भीरुकः च अत्यातुरो भूत्वा कार्यसिद्धिं प्रार्थयन् मे रोचते पुनरेकवारं पठामि भवान् अपि शूनोपरिचरो विहङ्गम इव अभिशलोलुपो भीरुकः च अत्यातुरो भूत्वा कार्यसिद्धिं प्रार्थयन् मे रोचते भवान् कथं दृश्यते मे रोचते कथम् अस्ति भवान् इत्युक्ते शूना इत्युक्ते वधास्थानम् or it can be even a slaughterhouse. Look at the lenience he is taking. He is telling the king, you look like the vultures that hover around the slaughterhouse for some abhishalolupaha, for some flesh or something, pieces that might be scattered there, who are eagerly waiting to pick them up. Anyat kim asti? अमीषा इज अभिलाषा इत्यपि अस्ति अभिलाषा इत्युक्ते प्रीतिः अत्र अभिलाष लोलुपः यथा तत्र विहङ्गमः पक्षी शूनो परिचरो that means near that वधास्थानम् अथवा तस्य मांसविक्रेतुः गृहपरिसरे यथा भीरुकः without any this thing any hesitation अत्यातुरः it will be eagerly waiting भवान् अपि तथा एव कार्यसिद्धिं प्रार्थयन् केवलं
कथं भवतः मनोरथ पूरणं भवति कार्यसिद्धिः इत्युक्ते तत् भवतः इष्टार्थं पूरयति इति तथा दृश्यते मे रोचते I like this scene of you like the bird hovering around that slaughterhouse महाराजस्य परिहासं करोति सखे कथं नातुरो भविष्यामि तत्र भवान् तु वदति आतुरः is very anxious न आतुरः how can I stop myself from not being very anxious सखे कथं न आतुरो भविष्यामि यदा सर्वान्तःपुरवनिता व्यापार प्रतिनिवृत्त हृदयस्य सा वामलोचना मे स्नेहस्यैकायनी भूता सर्वान्तःपुरवनिता व्यापार प्रतिनिवृत्त हृदयस्य सा वामलोचना मे स्नेहस्य एकायनी भूता प्रथमपादम् एव सर्वान्तःपुरवनिता व्यापार प्रतिनिवृत्त हृदयस्य मे स्नेहस्य सा वामलोचना एकायनी भूता सः वदति अत्र तु महाराजस्य स्थितिः अतीव करुणाजनकः अस्ति सौन्दर्यविषये सः इदानीं उन्मत्तः इव आचरति अस्तु सर्वान्तःपुरवनिता व्यापार प्रतिनिवृत्त हृदयः सः that is the विशेषण for अग्निमित्र सर्व एकैकपदं पश्यामः सर्व अन्तःपुरवनिताः महाराजस्य अन्तःपुरे बह्व्यः अनेकाः वनिताः स्त्रियः नार्यः सन्ति व्यापार इत्युक्ते तेषां तयोः ताभिः सह वार्तालापः प्रीतिव्यवहारः सर्वविध व्यापारः वाट् एवर् हि वास् डूयिङ्ग् एव्री डे किम् अवलोकनं भवति आलिङ्गनं भवति आलापनं वार्तालापः भवति तत् सर्वं प्रतिनिवृत्तः तत् कर्तुं मनः एव नास्ति प्रतिनिवृत्त हृदयः तादृशः मम इति हृदयस्य षष्ठी विभक्त्याम् अस्ति सर्वान्तःपुरवनिता व्यापार प्रतिनिवृत्त हृदयस्य मे I who is not at all interested in any sort of activities with all those in my harem, all the ladies in my harem. Sa Vamalochana, that Vamalochana ityukte Charunayana, Charulochana, Mama Snehasya Ekayani Bhuta. Snehasya ityukte Preetehe. Ekayani Bhuta, that means have been, my focus is single pointed in Malavika and I'm not interested in any of the activities with any other, any of those women in my Antahpura. Ekayani Bhuta, Ayana ityukte Ashraya. She has been the object of she has been the sole object. Ekayani Bhuta, she has been the sole object of my love. In this iti nishkranto atra dvitiyankah samapyate. In this technically speaking, this second act and how the events have happened, it is called as bindu. So there are different stages. Prathamam bijam, dvitiyam bindu. That means a seed is sown, slowly that will develop. How in a drama the progress happens. So this closing part, it's technically called as bindu. This is that which serves to keep up the connection or a link between the parts of the story. Atra bahuvaha amshaha jataha, spardha jata, malavika nirgata. There are so many happenings here, and when suddenly interrupted, idanim malavika gatavati, पुनः राजा विदूषकयोः सम्भाषणम् एवं
So by the exit of Malavika in the present case, so this like a link between all the happenings. So it's called as Bindu, and the seed that has been sown, like Malavikayah Prathamam Chitre Darshanam, Anantaram Katam Kim Abhavat Spardha Vishayah Jatah, Anantaram Sakshat Spardha Jata, Evameva Agre Kramena Gachati. Tadeva नाटकस्य विशेषणम्। अनन्तरं कालिदासस्य विषये अन्यदेकं वक्तुम् इच्छामि। See, again and again I am telling, it's first of all Malavikagnimitram is a love story. अस्तु केवलं तद्वा भवन्तः प्रायः अनुभूतवन्तः, कालिदास is not just a शृङ्गारकवि, शृङ्गारम् आवश्यकमेव जीवने, प्रीतिः आवश्यकी एव, किन्तु तन्मध्ये शास्त्र विषयानपि कथं सः योजयति. This is exactly called as कान्ता संहिता. See, प्रभु संहिता वेदाः एवमेव करणीयम् इति वदन्ति. मित्र संहिता इतिहास पुराणानि मित्रवत् यथा स्नेहितः वदति एतत् एषः मार्गः उत्तमः, एषः मार्गः उत्तमः न इति मार्गद्वयमपि दर्शयति. भवान् यथा इच्छति तथा करोतु इति मित्रवत् आचरति, इतिहासपुराणानि आचरन्ति. किन्तु काव्यं तत्र वैशिष्ट्यं किम् इत्युक्ते, इदानीं कटु औषधम् अतीव तिक्तम् अस्ति, वेरी बिटर मेडिसिन. शास्त्र cannot be mastered by everybody. We have our own limitations. तत्र बहु अभ्यासः, गुरोः आवश्यकता, अस्माकम् अपि बहु परिश्रमः, मेधाशक्तिः, तत्र आजन्मनः संस्कारः आवश्यकः. काव्यस्य तथा न. यः कोऽपि काव्यं पठित्वा काव्यस्य व्याजेन, काव्यस्य कारणेन सः अपि संस्कारवान् भवितुं शक्यते. अतः कालिदासादयः ये कवयः सन्ति ते शास्त्रकवयः, तेषां केवलं कवित्वं न. क्षेमेन्द्रः इति काश्मीर देश इति, देश इत्युक्ते प्रदेश, बहवः किं प्रायः 90% संस्कृतकवयः काश्मीरप्रदेशस्य एव. क्षेमेन्द्रः कविकण्ठाभरण इति तत्र एतत् कविविषये वदति. कवि अनन्तरं शास्त्रकारस्य द्वे वर्त्मनि गिरो देव्याः शास्त्रं च कविकर्म च प्रज्ञोपज्ञं तयोराद्यं प्रतिबोद्भवम् अन्तिमम्. द्वे वर्त्मनि, वर्त्म इत्युक्ते मार्ग, देव्याः सरस्वती देव्याः मार्गद्वयमस्ति. किं किं शास्त्रमार्गमस्ति, कवितामार्गमस्ति, कविमार्गमस्ति. प्रज्ञोपज्ञं तयोः आद्यम्, आद्यम् इत्युक्ते प्रथमम् इत्युक्ते शास्त्रं. प्रज्ञोपज्ञं, प्रज्ञा बुद्धिसामर्थ्यं अवलम्ब्य भवति. द्वितीयम् अन्तिमम् इत्युक्ते तत्र द्वितीयं कविकर्म इत्युक्ते काव्यं. प्रतिबोद्भवं, प्रतिभा इत्युक्ते किं, प्रतिभायाः डेफिनेशन् वदति भट्टतौतः इति कविः. प्रतिभा नवोन्मेषशालिनी प्रज्ञा मता. प्रज्ञा इस् द बुद्धि. नव उन्मेषशालिनी. गत अवधौ अहम् उक्तवती, प्रतिदिनं सूर्योदयः भवति, प्रतिदिनं सूर्यास्तः भवति. अस्माकं वयं यदा पश्यामः, ओ सूर्योदयः अभवत्, सूर्यास्तम् अभवत्, एवं चिन्तयामः. किन्तु प्रतिभावान् कवेः मनसि स एव सूर्योदयः, स एव सूर्यास्तः भिन्न भिन्न मनसि अंतरंगे, तस्य अंतरंगे भिन्न भिन्न विषयाः स्फुरन्ति. तत्र अहम् एकां लघुकथाम् उक्त्वा विरमामि अद्य, यतः अग्रिम अवधौ तृतीयाङ्कस्य आरम्भः भवति. बल्लाळसेनस्य भोजप्रबन्धे तत्र कालिदासस्य बहु, अत्र तु कालिदासकाव्यानां विषये वदामः चेत् इट्स् अ वेरी गंभीर स्वरूपेण पश्यामः.
किन्तु बल्लाळसेनस्य भोजप्रबन्धे कालिदासस्य चातुर्यं वयं पश्यामः। चत्वारः पण्डिताः धारानगरीम् आगतवन्तः अन्यस्मात् प्रदेशात्। तेषां बहु सामान्य राजाश्रयं सर्वे इच्छन्ति खलु, अतः ते आगताः। किन्तु कवित्वे तेषां किञ्चिदपि कौशलं, कुशलता, नैपुण्यं नासीत्। ते किं कृतवन्तः, सायङ्काले आगतवन्तः, नगरे कालीमन्दिरम् आसीत्, तत्र सर्वे गतवन्तः। तत्र सामान्यतः पूर्वं होटेल् किमपि नासीत्, मन्दिरे छत्र, धर्मछत्र इत्यपि भवति, कुत्रचित् कालीमन्दिरस्य पार्श्वे ते सर्वे गतवन्तः। किञ्चित् विश्रान्तिं स्वीकृत्य मन्दिरस्य तत्र प्राङ्गणे उपविष्टवन्तः। कवित्वे तेषां किञ्चिदपि अभ्यासः अपि नास्ति, प्रतिभा अपि नास्ति। किं कुर्वन्ति, किन्तु महाराजः भोजः कविताप्रियः, किं कुर्मः, कथमपि महाराजं तोषयेम इति चिन्तयित्वा कविताम् एकं पद्यं रचयितुं बहु प्रयासं कुर्वन्ति। एकः वदति, भोजनं देहि राजेन्द्र इति एकं पादस्य एकभागं वदति, एकं पादं भोजनं देहि राजेन्द्र। अन्यः पुनः बहुधा चिन्तयति, घृतसूपसमन्वितम् इति सः कथमपि कष्टेन वदति। पुनः अग्रे न स्फुरति द्वितीयार्धं, बहु चिन्तयन्ति, किं कुर्मः इति। कथमपि श्लोकः पूरणीयः, चत्वारः पादाः, भोजनं देहि राजेन्द्र, अनुष्टुप् छन्दः 8 अक्षराणि सन्ति। द्वितीयपादे घृतसूपसमन्वितं समाप्तं, किं कुर्मः द्वितीयार्धम् इति। तदा कालिदासः तत्र आगच्छति, सः पश्यति एते किं बहु चिन्तिताः सन्ति, कारणं पृच्छति। अनन्तरं सः हसति, एकं श्लोकं पूरयित्वा तद् दत्त्वा लिखित्वा दत्त्वा गच्छति। अनन्तरम् अग्रिमदिने एते आस्थानम् आगच्छन्ति, स्नानादिकं कृत्वा शुभ्र वस्त्रधारिणः। भोजराजः तेषां विषये पृच्छति, ते वदन्ति, महाराज वयं कवितां श्रावयामः इति। अनन्तरम् अस्तु श्रावयतु इति महाराजः वदति। तेषु एकः पठति, भोजनं देहि राजेन्द्र, घृतसूपसमन्वितं, माहिषं च शरच्चन्द्र चन्द्रिकाधवलं दधि। पुनरेकवारं, प्रायः अनेके भवत्सु अनेके जानीयुः, ये न जानन्ति तेषां कृते वदामि। भोजनं देहि राजेन्द्र, घृतसूपसमन्वितं, माहिषं च शरच्चन्द्र चन्द्रिकाधवलं दधि। केवलं तत्र माहिषम् एकं पदम्, अनन्तरं शरच्चन्द्र चन्द्रिकाधवलं दधि। महाराजः एतत् श्रुत्वा कालिदासस्य मुखं पश्यति, सः अवगच्छति। अनन्तरं वदति, किञ्चित् पुरस्कारं दत्त्वा सः वदति, ये प्रथमार्धं रचितवन्तः ते जीवने कदापि कवितारचनायां तैः कवितारचनायां प्रयासः न करणीयः। Those who have composed the first part of the poem, they should never embark or take the task of composing any poem henceforth. द्वितीयपादे केवलं द्वितीयार्धं पुरस्कारम् अर्हति। Only the second part, second half is worth getting some reward इति वदति। तत्र कालिदासः किं लिखितवान् आसीत्, माहिषं च शरच्चन्द्र चन्द्रिकाधवलं दधि। What had they said? Bhojanam dehi Rajendra, oh king, give us food. What do we want? Ghrita soup samanvitam. What do they want? Tuppa, tove, that soup and dal. We want rice. Even there is no beauty even in the bhojana there, what they tell. So we want food that has anna, ghritam is ghee, soup, dal. That the meal that consists of ghrita, soup
that way, please give king. So along with that, Kalidasa had told Mahisham Dadhi. Dadhi is curds. Mahisham Dadhi, the curd that has been made out of buffalo's milk. And see, you should know how thick is buffalo's milk. If you may put that, if the milk is fermented and when you make curds, how thick the curds are and how taste wise and color also, it will be creamish. Sharatchandra Chandrika Dhavalam. Sharatchandra, Sharat Kale Akashe Meghaha na bhavanti. Yada Chandrika, on a full moon day, if you see the sky, the sky will be crystal clear, no clouds. There the moon will be shining, and the moon on the full moon day, he will not be white. Sort of yellowish tinge will be there. So look at the comparison of whether it is whoever has written. That is what I feel. To write such a beautiful poem, definitely why can't we give the credit to Kalidasa? Mahisham cha Sharatchandra Chandrika Dhavalam Dadi. That one katori of curds with whatever it is, if that is given, that will definitely, anybody will relish that meal. Mahisham cha Sharatchandra Chandrika Dhavalam. Dhavalam, the color, that white. It is not white as that whitewash, no. Sharatchandra Chandrika Dhavalam Dadhi. Along with that rice, ghee and that soup, this also you give. So the king knew that it is only Kalidasa who can compose like this. And he gives reward to those Brahmins, telling not to try any poetry from then onwards. And only for the second half he rewards them. अत्र तु केवलं कालिदासस्य कविता चातुर्यं पदशक्तिः वाक्पटुता तत्सर्वं द्योतयितुं तत्र बल्लाळसेनः धारानगर्यां भोजराजस्य आस्थाने कालिदासः इति एकः कविः कथं तस्य the king was rewarding अक्षरलक्षा. He was so fascinated by Kalidasa's the moment Kalidasa opened his mouth, Bhoja used to feel, he used to enjoy it like anything. And some say the people who are in charge of the treasury, they were so worried. It's getting emptied by giving all the money to Kalidasa. They planned something and others were jealous. So many stories like this in that Bhoja Prabandha. Astu, kevalam Kalidasasya Kavita Shakteha Udaharanam Datum Uktavati. Adya Dvitiyaha Ankaha Samaptaha. Agrima avadhau tritiyankasya etat pashyamaha kim punaha katha katham agre gacchati agnimitra malavikayoho punaha darshanam bhavati va dharini kim karoti anantaram dvitiya ragni asti iravati iti sa itopi kinchit sapi yuvati बहु सुंदरी अपि मालविकायाः आगमनात् पूर्वं राजा तस्याम् अतीव आसक्तः अत्यंत प्रीति युतः आसीत् इदानीं सा किं करोति पुनः एतयोः परस्पर ईर्ष्या कलहः महाराजस्य पुनः विरहावस्था सर्वम् अग्रे अनुवर्तते तत् सर्वम् आस्वादयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्ति शान्ति शान्तिः क्षम्यताम् अहं प्रश्नानां विषये न दृष्टवती एकवारं यदि समयः अस्ति ब्लेजिंग very strong damage retina see interesting see blazing sun atra sah sakshat vaitalikah blazing sun tasya sadrishyam na kalpayati suryasya even blazing sun is sometimes essential. He cannot be always mild. So please don't take that blazing sun's this thing as a king like a sun. Madvachanam mama vachanam satyam. What is the meaning of shvaha? Shvaha is tomorrow. Anything else?
Who is na atur? Naturaha. Na aturaha. The king is naturaha. How can I be not anxious? Aturaha is anxious. Na aturaha. How can I be not anxious? Instead, astu. तावदेव इति मन्ये. अस्तु, सर्वेषां शुभरात्रिः. मिलामः सोमवासरे 6:30 धन्यवादाः.